परिपूर्णकृपाकटाक्षदास्तर्थं दुर्गा परमेश्वरम्बिका परिपूर्णप्रसादफलस्तर्थमाञ्जनेयत्रमाहवं महावीराधर्माहवं हनुमतेर्माहवं तद्वज्ञानप्रदाधर्माहवं सीतादेवीमुद्राप्रदाजगाधर्माहवं अशोकवनिका जयन्द्रैर्माहवं सर्वमाजाविबन्धुराधर्माहवं सर्वबन्धुविमोक्त्रैर्माहवं रामदूताधर्माहवं शिवभक्तान्मे स्वामिनेर्माहवं पुष्पार्चनं समर्पयामि फलताम्बूलनारङ्गफलताम्बूलं एतदनन्तरम् आचमनीयं समर्पयामि अन्ते विद्युज्ज्योतिरसद् ब्रह्मसूत्रे गणेष्ठं कर्णध्वंत्वे गणरचिते कुण्डले धारयन्तं सुद्धोपीनं कपिचरव्रतं कामरूपं कपेन्द्रमुद्रं वायोरणशुपदं वज्रदेहं वरेण्यमग्नेयाद्रमाहवं नीलाञ्जनदीपं दर्शयामि। And then until October.